गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीद सादनम्। ओं श्री महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम् हवन् देवी जुजुषा न घृताची शग्मान्नो वाचमुषति शृणोतु। ओं श्री महासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सद्गुरुचरणारविन्दाभ्यां नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओं शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया वायुवश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वायमे सुत महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वायमे सुत अपाश्न्युष्णिमपारक्षः अपाश्न्युष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजीतागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानः शन्तमा भवन्तु। दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते। सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीव प्रभवात् काचित् अक्षय्यात्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सोरुः सती न निवर्तते। एवं नानासमुत्थानाः कालाः संवत्सरग्श्रिताः अनुषश्च महसश्च सर्वे समभयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते। अधिसंवत्सरं विद्यात् तदेव लक्षणे अनुभिश्च महद्भिश्च समारूढः प्रदृश्यते। संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते। पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्प्रणीयते। एकगुंहि शिरो नानामुखे कृत्स्नं तदृतुलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितं त्वेव दिह्यते। शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति। शुक्रन्ते अन्यद्यजतन्ते अन्यत् विषुरूपे अहनीद्यौरिवासि विश्वाहि माया तवसि स्वधावः भद्राते पूषन्निहरातिरस्त्विति। नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात्। एतद्वै संवत्सरस्य प्रियतमगुं रूपं
योऽस्य महानर्थ उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात् साकञ्जानागुं सप्तथमाहुरेकजं षडुद्यमा ऋषयो देवजायिति तेषामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि रूपशः कोणुमर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्याजसखिविदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदीगुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुरुतुनानुद्यमानः विननादाभिधावः षष्ठिश्चत्रिपुंशकावल्गाः शुक्लकृष्णौ च षष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनादयतेत्यन्यान् अमूगश्च परिरक्षतः एतावाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनां तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा प्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरीणं कर्मफलं वर्षाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेनाव्यथयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी या वै प्रदाभ्रगृह्यन्ते संवत्सरात्ताभ्रगृह्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्ते चाद्गणन्नास्ति ऋभूनां तन्निबोधत कनकाभानि वासागुंसि अहतानि निबोधत अन्नमश्नीतमृज्मीत अहं वो जीवनप्रदः एतावाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोन्वन्तो भिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषमुखमिव सन्नद्धाः सह ददृशेः अपध्वस्तैर्वस्तिवर्णैरिव शिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषी विद्यात् अक्ष्णयोः क्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाचः प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वैक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेहवस्वतपसः भद्रं दधातु ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः
नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परादुर्वाहमृषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुद्यासगुं शिवामदस्ताञ्जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापातं प्राणापानो मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्य स्तम्मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 शन्नो वातः पवतां मातरिश्वा शन्नस्तपतु सूर्यः अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयतां समुषानो व्युच्छतु समादित्य उदेतु नः शिवा नश्यन्तमा भव सुमृडीका सरस्वती माते व्योमसन्दृशी इडायैवास्त्वसि वास्तु मद्वास्तु मन्तो भूयास्म मा वास्तोच्छित्स्मह्यवास्तु स भूया योऽस्मान् वेष्टियं च वयं द्विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्म मा प्रतिष्ठायाश्चित्स्मह्य प्रतिष्ठस्स भूया योऽस्मान् द्वेष्टियं च वयं द्विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगो हि विश्वभेषजो देवानां दूत ईयसे द्वाविमौ वातौ वातः सिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि दीवसे ततो नो देहि भेषजं ततो नो मह आवह वात आवातु भेषजं शम्भोर्मजो भोर्नो हृदे प्रण आयुगुंषि तारिषत् इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुस्साश्वः सह यन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्येनार्तां देवता प्रपद्ये श्मानमाखनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अंतरिक्षम् उर्वन्तरं बृहदग्नजः पर्वताश्च यजावातः स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानशानि प्राणापानो मृत्योर्मापातं प्राणापानौ मामाहासिष्टं मयि मेधां मयि प्रजां मय्यग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः कयानश्चित्र आभुवदूती सदा वृधः सखा कयासि चिष्ठया वृता कस्त्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः दृढाचिदारुदेवसु अभीषुणः सखीनामविता जरितॄणां शतं भवास्यूतिभिः वयस्सुपर्णा उपसेदुरीन्द्रं प्रियमेधा ऋषयो नाधमानाः अपध्वान्तमूर्नुहि पूर्धिचक्षुर्मुमुग्ध्यस्मान्निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः ईशानावार्यानां क्षयन्तीश्चर्षणीनाम् अपोजाचामि भेषजं सुमित्रा न आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च वयं द्विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन
महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जन्मथा आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्ष अग्निशान्तिर्वायुशान्तिरादित्यशान्ति चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापशान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागश्रेश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाशिषुः उदायुषा स्वायुषो दोषधीनागुं रसेनोत्तर्जन्यस्य शुष्मेणोदस्था ममृतागुम् अनु तच्चक्षुर्देवहितं पुरस्ताच्चुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगुं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमदीतास्याम शरदः शतं जियोक्च सूर्यं दृशे यमुदगान्नहतोर्नवाद्विभ्राजमानः शरीरस्य मध्यात्समा वृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोदन्यसे ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेजं पृथिवीं ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगुं सदेवाय देहं वेद तदहं धारयामि मामद्वेदोऽधिविस्रसत् मेधामनीषेमा विशतागुं समीची भूतस्य भव्यस्यावरुध्यै सर्वमायुर्याणि सर्वमायुर्याणि आभिर्गेर्भर्यदतो नवो नमाप्यायज हरिवो वर्धमानः यदा स्तोतृभ्यो महिगोत्रा रुदासि भूयिष्ठभाजो अथ ते स्यामा ब्रह्म प्रावादिष्पतन्नो मासीत् ॐ शान्तिः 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 न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदांत विज्ञान सुनिश्चितार्थाः संन्यासयोगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दह्रं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसग्रस्थं तत्रापि दह्रं गहनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः हरिः ओम्।